हरे कृष्ण। अभयप्रदानस्तोत्रं। श्रितानं स्वपादं मनोभीष्टदाने स्फुरद्रूपमोहप्रहारिप्रभाव अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। रजोहीनतेहीनपादाम्बुजातं प्रपन्नः प्रयाति प्रकृष्टप्रमोदम् अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। घनानन्दते पादपद्मं प्रविन्दन् ननन्दीप्यमन्दं सदानन्दमेति अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। वदान्यो वदान्यो वदान्योऽस्ति कस्त्वत् ततोऽहं यतेऽहं ते पादमापम् अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। दयालो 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 दयां कुर्व मोघां पदं ते प्रपद्ये अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। यथाशक्तिपादास्तुतिं ते पणार्य प्रगीतं पठन्तं प्रमोदं भजन्ति अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। न जानामि ते पादसेवाविधानं यथाशक्ति किन्तु स्वयं स्तौमि नौमि अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। महापद्विनाशाय ते पादरेणो प्रभु स्यादतस्त्वां विपन्नोऽहमापम् अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। भुजङ्गे भुजङ्गेन कृष्णावधूते सगीतं सुगीतेन लोके पठेद्या अवत्वं सदा श्रीगुरुराघवेन्द्र प्रभो मे शिरस्याशुहस्तं निदेहि। इति श्रीकृष्णावधूतकृत अभयप्रदानस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु।